इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी कृष्यर्थशास्त्रीणां 32तमस्य अन्ताराष्ट्रिय सम्मेलनस्य उद्घाटनं विहितवान्, सम्बोधितवान् च। भारतं खाद्य समृद्ध राष्ट्रमस्ति, सममेव वैश्विक खाद्य सुरक्षायाः, वैश्विक पोषण सुरक्षायाश्च उपायेषु संलग्नमस्ति। केरलराज्ये वायनाड क्षेत्रे भूस्खलन प्रभावित क्षेत्रेषु सेनाद्वारा मानवीय साहाय्योद्धार कार्याणि निरन्तर्येण प्रचलन्ति। बांग्लादेशे आरक्षण विरोधी प्रदर्शनकारिणः 9 सूत्रगताभ्यर्थनानि गृहीत्वा श्वः आरभ्य देशव्यापिनः असहयोगक्रान्तेः घोषणां कृतवन्तः। अपि च अमेरिकादेशः पश्चिमैशियायां वर्धमानां व्याकुलताम् अन्वीक्ष्य स्वीय सैन्योपस्थितिं संवर्धयितुं निर्णयं निर्णीतवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना समुदीरितं यत् भारतं खाद्य समृद्ध राष्ट्रमस्ति, सममेव वैश्विक खाद्य सुरक्षायाः, वैश्विक पोषण सुरक्षायाश्च उपायेषु संलग्नमस्ति। असौ अग्रे अवदत् यत् सर्वकारः संशोधनैः सह कृषिक्षेत्रं सुदृढं कुर्वन् अस्ति, अथ च अस्योद्देश्यं कृषकाणां जीवने संशोधनस्य आनयनं वर्तते। अद्य नवदिल्ल्यां कृष्यर्थशास्त्रीणां 32तमम् अन्ताराष्ट्रिय सम्मेलनं सम्बोधयन् श्रीमोदी अवदत् यत् कृषिः प्रशासनस्य आर्थिकनीतेः केन्द्रबिन्दुः अस्तीति। अनेन पुनः भणितं यत् भारतं तृणधान्यानां, दुग्धस्य, द्विदलानाम्, उपस्कराणां च बृहत्तमः उत्पादकदेशो विद्यते। प्रधानमन्त्री उक्तवान् यत् भारतं रासायनिकमुक्त प्राकृतिक कृषिं संवर्धयति। अस्य वित्तीयवर्षस्य केन्द्रीयायव्ययकेऽपि सततकृषेः कृते ध्यानं प्रदीयते। श्रीमोदी अभिव्यक्तवान् यत् प्रशासनेन गत 10 वर्षेषु 900,000 नूतनानां ऋतुअनुकूलसस्यानाम् अनेकप्रकारकाः प्रदत्ताः। अमुना भणितं यत् देशस्य कृषिक्षेत्रे प्राविधिकप्रौद्योगिकीमपि उपयुञ्ज्यते। अपि च प्रधानमन्त्री किसान सम्मान निधि योजनान्तर्गतं एकेन नून्दनेन सह 10 कोटिः कृषकाणां वित्तकोषेषु धनं स्थानान्तरितं जातम्। एतस्मिन् अन्ताराष्ट्रिय सम्मेलने प्रायशः 75 देशानां सहस्राधिकाः प्रतिनिधयः भागं गृह्णन्ति। अस्य वर्षस्य सम्मेलनस्य विषयो विद्यते सतत कृषि खाद्य प्रणाली दिशि परिवर्तनम् इति। अस्मिन् अवसरे केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः अवदत् यत् प्रधानमन्त्रिणः श्रीमोदिनः नेतृत्वे भारतस्य कृषिवृद्धिः निरन्तरं विश्वे एव सर्वाधिकी वृद्धिः विद्यते इति। केरलराज्ये वायनाड क्षेत्रे भूस्खलन प्रभावित क्षेत्रेषु सेनाद्वारा मानवीय साहाय्योद्धार कार्याणि नैरन्तर्येण प्रचलन्ति। अद्य पञ्चमे दिवसेऽपि 13 शताधिकानि उद्धारकदलानि तथा च यन्त्राणि, परिष्कृतानि उपकरणानि च अन्वेषणकार्ये संलग्नानि सन्ति। सेना, आपत्मोचन बल इत्यादिभिः दलैः सह उद्धारकर्मचारिणः शवानाम् अन्वेषणे निरताः सन्ति। केन्द्रीय गृहमन्त्री अमित शाहः सर्वान् नागरिकान् आग्रहं कृतवान् यत् ते हर घर तिरंगा इत्यभियाने दत्तचित्ताः भवेयुः, पुनश्च एतस्मिन् अभियाने उत्साहेन भागं गृह्णन्ति इति। सामाजिक सञ्जालीयेकस्मिन् सन्देशे श्री शाहः जनान् त्रिवर्णात्मक ध्वजोत्तोलनम् अगस्त मासस्य 9 दिनाङ्कात् 15 दिनाङ्कपर्यन्तं स्वगृहेषु प्रदर्शयितुं वा आहूतवान्। असौ अवदत् यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः हर घर तिरंगा अभियानं विगत वर्षद्वये राष्ट्रियान्दोलनरूपेण विकसितं जातम्। श्री शाहः जनान् उक्तवान् यत् ते त्रिवर्णध्वजेन सह स्वच्छायाचित्रम् इति गृह्णन्तु, तथा च हर घर तिरंगा इति सञ्जालपुटे हरघरतिरंगा.com इत्यत्र प्रेषयन्तु। सर्वोच्च न्यायालय द्वारा आयोजितस्य विशिष्ट लोक न्यायालयस्य अद्य अन्तिमदिवसो विद्यते। अस्य प्रमुखोद्देश्यं नागरिकेभ्यः यथोचितं सरलं त्वरित न्यायप्रदानं चास्ति।
सर्वोच्चन्यायालयेन स्वीयस्य 75तमस्य वार्षिकोत्सवस्य उपलक्ष्ये अयं पदक्षेपः उत्थापितः। अवधेयं वर्तते यत् लोकन्यायालयाः सरलं कौशलयुतं च न्यायप्रदानं कुर्वन्ति इति, यत् द्रुतगतिं युतं अल्पमूल्ययुतं च भवति। अत्रावसरे सत्रं सम्बोधयन् विधिन्यायमन्त्री अर्जुनराम मेघवालः प्रख्यापितवान् यत् अस्मिन् लोकन्यायालये 1,000 प्रकरणानां निदानमपि जातं। तदनु समारोहे मुख्यन्यायाधीशः DY चन्द्रचूडः अपि लोकन्यायालयस्य समितिसंरचना विषयं प्रख्यापितवान्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। बांग्लादेशे आरक्षण विरोधि प्रदर्शनकारिणः साम्प्रतिके काले जातान् वधान् विरुध्य प्रदर्शनं कर्तुम् अपि च नवसूत्रगताभ्यर्थनानि प्रति बलं दातुं श्वः आरभ्य देशव्यापी क्रान्तेः घोषणां कृतवन्तः। एते प्रदर्शनकारिणः बांग्लादेशे मञ्चस्थाः भवन्तः प्रदर्शनं कुर्वन्ति। भेदभावी विरोधी विद्यार्थी क्रान्तेः समन्वयकद्वयेन ह्यः विभिन्नेषु सामाजिक सञ्चारपटलेषु निजकार्यक्रमाः उद्घोषिताः। सप्ताहद्वयस्यान्ते बांग्लादेशे ह्यः जातायां हिंसायां विविधेषु स्थलेषु 2 जनौ दिवङ्गतां प्राप्तवन्तौ, अनेके च व्रणिताः जाताः। ह्यः सायं शासनारूढस्य आवामी लीग इत्येतस्य महासचिवः मार्गपरिवहनमन्त्री च ओबैदुल कादरः ढाकायां जाते वार्ताहरसम्भाषणे कथितवान् यत् सुरक्षाकर्मिभिः विद्यार्थिनः नैव पीडितव्याः तथा च कारावासे न गृहीतव्याः इति। अमेरिकादेशः पश्चिमैशियायां वर्धमानां व्याकुलताम् अन्वीक्ष्य स्वीयसैन्योपस्थितिसंवर्धनाय निर्णयम् एकं निर्णीतवान्। परिवर्तनमिदम् इस्रायेलद्वारा अधुनावधौ हमास हिजबुल्ला इत्यनयोः नेतृषु कृतप्रहाराणां प्रत्युत्तरे पश्चिमैशियायाम् अभिमुखहिंसाम् अभिलक्ष्य समागतम् अस्ति। एतेषां प्रहाराणाम् अनन्तरं नैरन्तर्येण कठोराचरणस्य समाह्वानानि अपि समागतानि सन्ति। अमेरिकायाः रक्षाविभागेन एकस्मिन् प्रसङ्गे ख्यापितं यत् रक्षामन्त्री लॉयड ऑस्टिन इत्येषः यूरोपीय पश्चिमैशिया क्षेत्रयोः अतिरिच्य बैलिस्टिक प्रक्षेपास्त्र रक्षा सक्षम समूहान् नियोजयितुमपि आदेशं प्रदत्तवान्। अमेरिकादेशीयः रक्षाविभागः समुदीरितवान् यत् असौ एकं योद्धृविमानं पश्चिम एशिया क्षेत्रं प्रति नेष्यति इति। अवधेयं वर्तते यत् ईरानदेशस्य राजधान्यां तेहरान नगरे हमास नेतुः इस्माइल हानियेह इत्येतस्य मंगलवासरे च बैरूतनगरे वरिष्ठस्य हिजबुल्लाह इत्यस्य सेनापतेः फौद शुकर इत्येतस्य च वधेन क्षेत्रीययुद्धस्य सङ्कटम् अस्ति। प्रत्युत्तरे च ईरानदेशेनापि कठोराचरणस्य समाह्वानं प्रदत्तम्। प्रियाः श्रोतारः, संस्कृतजगता सम्बद्धैः विभिन्नैः क्रियाकलापैः संवलितस्य संस्कृतसाप्ताहिकीति विशिष्टकार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः रविवासरे मध्याह्ने 1:30 भविष्यन्ति। भवन्तः सर्वे श्रोतुं प्रभवन्ति। अन्ते च मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्र मोदी कृष्यर्थशास्त्रिणा 32तमस्य अन्ताराष्ट्रिय सम्मेलनस्य उद्घाटनं विहितवान्। सम्बोधितवान् च भारतं खाद्य समृद्ध राष्ट्रमस्ति, सममेव वैश्विक खाद्य सुरक्षायाः वैश्विक पोषण सुरक्षायाश्च उपायेषु संलग्नमस्ति। केरलराज्ये वायनाड क्षेत्रे भूस्खलन प्रभावित क्षेत्रेषु सेनाद्वारा मानवीय सहायोद्धार कार्याणि नैरन्तर्येण प्रचलन्ति। बांग्लादेशे आरक्षण विरोधि प्रदर्शनकारिणः नवसूत्रगताभ्यर्थनानि गृहीत्वा श्वः आरभ्य देशव्यापिनः असहयोगक्रान्तेः घोषणां कृतवन्तः। अपि च अमेरिकादेशः पश्चिमैशियायां वर्धमानं व्याकुलताम् अन्वीक्ष्य स्वीयसैन्योपस्थितिं संवर्धयितुं निर्णयं निर्णीतवान् इति वार्ताः।